अद्य ये प्रमुख वक्तारः अतिथयश्च सन्ति तेषां परिचयं कारयितुम् इच्छामि। अद्य सारस्वत अध्यक्षत्वेन प्राप्ताः सन्ति प्रोफेसर मधुसूदन पेन्ना महोदयाः। एते योग न्याय दर्शने कृतपरिश्रमाः सन्ति। तथैव ते कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य कुलपतयः सन्ति। तत्रैव विभागाध्यक्षाः अपि सन्ति। एतेषाम् अन्यः परिचयः एतावत् यत् एते साहित्यिकाः अपि सन्ति। एतेषां महाकाव्यद्वयं 5 लघुकाव्यानि च प्रदर्शितानि सन्ति। तेषां तत्रैव तेभ्यः साहित्य अकादमी पुरस्कार नवी दिल्लीतः प्राप्तः वर्तते। तथैव एतेषां योगदानं परिलक्ष्य एतेभ्यः तिरुपति राष्ट्रीय संस्कृत विद्यापीठ पक्षतः डीलिट इति पुरस्कारेण अपि एते सभाजिताः सन्ति। आचार्याणाम् अस्मिन् कार्यक्रमे अहं स्वागतं व्याहरामि। नमस्कार आचार्य। तथैव अस्माभिः सह सन्ति रामचन्द्र आचार्याः। एते एस्व्यासा विश्वविद्यालयस्य विश्रान्तकुलपतयः सन्ति। तथैव अखिल भारतीय गुरुकुल प्रकल्पस्य प्रमुखाः अपि सन्ति। वेद विज्ञान शोध संस्थानस्य अध्यक्षाः अपि सन्ति। एतेषामपि अस्मिन् कार्यक्रमे स्वागतं व्याहरामि। तथैव इयं भामती कार्यशाला यैः एतावत् मार्गदर्शनेन चालिता तेषामपि पुष्कराचार्याणाम् अत्र स्वागतं व्याहरामि। पुष्कर देवपूजारी एते कालिकत् आदर्श महाविद्यालये सहायक आचार्याः सन्ति। वेदान्ते तथा न्याये कृतपरिश्रमाः सन्ति। एतैः एव इयं कार्यशाला सुचारुरूपेण प्रचालिता। तेषामपि अत्र स्वागतं व्याहरामि। तथैव वेद विज्ञान शोध संस्थानस्य गौरवनिदेशकाः तथैव वेद विज्ञान गुरुकुलस्य प्राचार्याः महाबलेश्वराचार्याः तेषामपि अस्मिन् कार्यक्रमे अहं स्वागतं व्याहरामि। इदानीं वेद विज्ञान शोध संस्थानस्य गौरवनिदेशकान् महाबलेश्वराचार्यान् प्रार्थये यत् कार्यक्रमस्य प्रास्ताविकं कुर्वन्तु। नमः सर्वेभ्यः। विशिष्य ज्येष्ठान् रामचन्द्राचार्यान् तथैव सुहृद्वरान् मधुसूदन पेन्ना महाभागान् प्रणम्य विशिष्य यः पाठितवान् वेदविज्ञान शोध संस्थानस्य अंतर्गततया भामती कार्यशालां तस्मै पुष्करदेव पूजारी महोदयाय अपि अभिनन्दनानि वदन् प्रास्ताविकं किञ्चित् वच्मि। प्रायः मासषट्कं यावत् वेदविज्ञान शोध संस्थानस्य कर्नाटक संस्कृत विश्वविद्यालयस्य च सहयोगेन भामती कार्यशाला प्रचारिता। तत्र शीर्षकं वर्तते सारस्वत ग्रंथाध्ययन माला इति। अस्यां मालायां प्रथममणित्वेन अथवा शिखामणित्वेन वा विराजते भामती कार्यशाला। यतः पूर्वं यद्यपि ऑनलाइन माध्यमेन अस्माभिः पाठाः योजिताः, अस्मिन् पर्याये विशिष्य भामत्याः अध्ययनं चिन्तितं, पंक्तिशः उन्नयनम् इति चिन्तितम् अध्ययनं। यतोहि वेदान्तसारः, पंचदशी इत्यादीनां ग्रन्थानाम् इदानीं यूट्यूब मध्येपि बहुधा पाठाः उपलभ्यन्ते। क्वचित् तत्र संस्थासु कार्यशालाः आयोजिताः यत्र अद्वैतसिद्धि सिद्धान्तदेशसंग्रहः इत्यादीनां पाठाः अपि आयोज्यन्ते। किन्तु भामती चतुस्सूत्र्याः पाठः व्यवस्थितरूपेण पङ्क्त्युन्नयन प्रकारेण
न एतावता योजिता इति कृत्वा अस्मिन् पर्याये वेदविज्ञानशोधसंस्थानस्य सारस्वतग्रन्थाध्ययनमालायां भामत्याः अध्ययनं चतुस्सूत्र्याः अध्ययनं भवतु इति चिन्तितं। तत्र विशिष्य अस्याः कार्यशालायाः गौरववर्धनमभूत् यतः कर्णाटकसंस्कृतविश्वविद्यालयस्य सहयोगः प्राप्तः। अत्र विशिष्य वक्तव्यं वर्तते यत् प्रायेण 30 अथवा 40 जिज्ञासवः अत्र पञ्चीकरणं कृतवन्तः। तत्र उपशतं जनाः प्रतिपर्यायं पाठं श्रुतवन्तः, प्रश्नानाम् उत्तरं दत्तवन्तः, आशयान् प्रकटितवन्तः इति विशेषः। तत्र निदानभूतः वर्तते पाठकः पुष्करः। यतोहि पाठकस्य प्रभावेणैव श्रोतारः नियतम् आगच्छन्ति। तथा चिन्तयामश्चेत् उपान्त्यपाठपर्यन्तम् अपि बहवः छात्राः नित्यं श्रुतवन्तः, 70 छात्राः नित्यं श्रुतवन्तः, ते तद्वशात् उपकृताश्च बभूवुः। अतः वेदविज्ञानशोधसंस्थानस्य सम्प्रेरकाः रामचन्द्राचार्याः अध्यक्षाश्च एतादृशकार्येषु ते विशेषेण अभिवन्द्यन्ते। यतोहि ते तु वेदान्तग्रन्थेषु सर्वत्रापि तेषामेव विशिष्टा काचन दृष्टिर्वर्तते। ज्येष्ठानां मैसूरु नगरे तैः अध्ययनं च कृतम्। अतः तादृशाः विद्वांसः अस्माकं प्रेरकाः सन्ति। अद्य विशेषेण विद्वांसः अत्यन्तं स्नेहशीलाः, मधुसूदन महाभागा, देवनाथाचार्य प्रभृति अनेकेषां विशेषोपन्यासः अपि अभवत्। तथैव विशिष्य पुष्कर देवपूजारी महोदयः अपि अभिवन्द्यते। तथैव संयोजकाः अथर्वाचार्याः, रघुवाचार्याः, भोजराजाचार्याः, नचिकेताः, अन्ये च वेदविज्ञानगुरुकुलीय आचार्याश्च अत्र सहकारं दत्तवन्तः। कर्णाटकसंस्कृतविश्वविद्यालयम् अपि वयम् अस्मिन् क्षणे विशेषेण स्मरामः। भूयो भूयः एतादृश कार्यक्रमः वेदविज्ञानशोधसंस्थानपक्षतः आयोज्यते। तत्र विदुषां सहकारः भवतु, समेषां शुभाशयाश्च भवन्तु इत्युक्त्वा पुनः ज्येष्ठान् प्रणम्य विशिष्य श्रोतृवृन्दमपि, यतोहि जिज्ञासवः सन्ति, श्रोतारः सन्ति चेत् पाठकानाम् उत्साहः वर्धते, प्रत्यक्षपाठे वा परोक्षपाठे वा उभयथापि। तद्दृष्ट्या श्रोतृवृन्दः अपि अत्र वेदविज्ञानशोधसंस्थानपक्षतः तेभ्यः अपि शुभकामनाः उच्यन्ते। इत्येतावदुक्त्वा अहं मामकीनं वचः उपसंहरामि। सर्वेभ्यः पुनः प्रणामाः निवेद्यन्ते। ओम मधुसूदन पेन्ना महोदयाः प्रार्थ्यन्ते यत् अस्मान् उद्बोधयन्तु इति। हरिः ओम्। अस्मद्गुरुभ्यो नमः। वेदविज्ञानशोधसंस्थानस्य कर्णाटकसंस्कृतविश्वविद्यालयस्य च द्वारा या भामती कार्यशाला आयोजिता, तस्याः अद्य समापनकार्यक्रमे अहम् आहूत इति अहम् आत्मनः धन्यतां मन्ये। सर्वदा स्थाने शोभते एतादृशशास्त्रकार्यशालानाम् आयोजनम्। अत्र यथा महाबलेश्वरभट्टमहोदयेन संसूचितं तथा 40,100 जिज्ञासूनाम् उपस्थित्या संशोभिता इयं कार्यशाला इति श्रुत्वा महान्तं प्रमोदम् अनुभवामि। अद्वैतसम्प्रदायस्य प्रचारप्रसार कार्ये निमग्नमेतत् संस्थानं वेदविज्ञानशोधसंस्थानमिति। एतद् गुरुकुलं बहु परिचितं मम अन्येषाञ्च। एतादृशसंस्थानद्वारा ये आचार्याः निर्मीयन्ते
ते आचार्याः भारते तत्र तत्र बहुत्र योग्यस्थानेषु संस्कृतप्रचारादिकं निर्वहन्तः सन्ति इति श्रुत्वा महान् प्रमोदो भवति। यतः एते एव हि तरुणाः शास्त्रप्रचारे बद्धकटयः शास्त्रसौगन्ध्यं सर्वत्र वितन्वन्ति इति महतः प्रमोदस्य विषयः। एवं संस्कृतशास्त्रपरम्परा वर्धताम् अभिवर्धताम् इति भावयन् सर्वविधशुभकामनाः वितरन् अहम् अद्यतनविषयस्य सन्दर्भे किञ्चित् वक्तुमिच्छामि। आदौ तावत् आयोजकानाम् अभिनन्दनं करणीयम्। ततश्च ये तावदत्र शास्त्रपाठकाः अर्थात् अध्यापयितारः तेपि अस्माकं सुहृदः पुष्कर देवपूजारी महोदयाः। भामती ग्रन्थस्य पाङ्क्तम् अध्ययनम् इति अत्यन्तम् उपयोगी, तत् समकालं तत् कठिनमपि। यतः तत्र एकया दृष्ट्या साहित्यम् आगच्छति, आलङ्कारिकं, यतः बहुविध रीतयः तत्र प्रदर्श्यन्ते, तथा युक्तयः दर्श्यन्ते, मीमांसाशास्त्रमपि तत्र उल्लिखितं भवति। अतः सर्वदा भावयामि यस्य तत्तत् शास्त्र ज्ञानं सम्यक् न भवति तस्य कृते भामती पाठनमिति शिरशूलाय कल्पते। अतः बहवः ततः बिभ्यति यत् भामती इति किञ्चित् कठिनम् इत्येव वदन्ति। अर्थात् कठिनः ग्रन्थः, कठिनं व्याख्यानम् इत्येव बहूनां मतम्। वाचस्पतिमिश्राणां ग्रन्थेषु अत्यन्त प्रसिद्धो ग्रन्थः भामती व्याख्यानग्रन्थः। यत्र वाचस्पतिमिश्रैः अद्वैतस्य भिन्नमेव स्वरूपं दर्शयितुं प्रयत्नः अकारि। वयं जानीमः यत् भामती व्याख्यानाध्ययनेन अस्माकं भाष्यपङ्क्तीनां समन्वयो भवति, तत उत्तरं नवीनयुक्तीनामपि आकलनं भवति। प्रायशः व्याख्यानानां स्वरूपम् अन्यादृशमेव अस्माभिः प्रतीयते यत् कानिचन व्याख्यानानि भवन्ति यत्र मूलवाक्यानामेव अनुवादः, तत् स्पष्टीकरणमिति। परन्तु यत्र पठितुः शङ्का वा जिज्ञासा वा भवति तत्र व्याख्याता अपि मौनं धारयति, सा समस्या अस्ति। अतः बहुषु व्याख्यानेषु अस्माकं जिज्ञासा उपशान्ता न भवति। वयं व्याख्यातुः मुखं पश्यामः, व्याख्याता आकाशं पश्यति, गगनमिति, तथा दृश्यते। परन्तु भामती व्याख्यानपठनसन्दर्भे अस्माभिः तादृशक्लेशः नानुभूयते, यतः अत्र भाष्यवाक्यस्य विवरणेन सह तत् उपसम्बद्धम् इतरत् चिन्तनमपि प्रदर्श्यते, तद् अत्यन्तम् उपयोगी। एवं भामती ग्रन्थस्य अस्माकं वेदान्तसम्प्रदाये महत्स्थानं वर्वर्ति इति वयं सर्वे जानीमः। प्राचीनकाले यदा मण्डनमिश्राः आसन्, सुरेश्वराचार्याः आसन्, तेषां तत्तद् ग्रन्थाध्ययनेन समाकलितानां विचाराणां यदा सङ्कलनं कर्तव्यमासीत् तदा भिन्नाः आचार्याः तत्तद् व्याख्यानमाध्यमेन तान् विचारान् एकत्र समचैषुः। तथा कृते प्रयत्ने अधुना अस्माकं पुरतः भामती व्याख्यानं विलसति, यत्र वयं पश्यामः मण्डनमिश्राणां विचारधारा। अतः भामती प्रस्थानमित्येव एकप्रस्थानम् आरब्धम्। भामती प्रस्थानम् इति भामतीकाराणां मतम् इति, तदनुगुणम् अप्पय्यदीक्षितादयः तदनन्तरकालेपि तां विचारधाराम् अग्रे निन्युः। तथा सा धारा अग्रे प्रावर्तत इत्यपि दृश्यते। तथा वाचस्पतिमिश्राणां प्रभावः गरीयान् आसीत्, नितरां स्थायुकः स च प्रभावः। यतः तत्र तर्कप्राधान्यं वर्तते। तर्कश्च यथा निरुक्तकारः वदति, मनुष्या वा देवान् अब्रुवन् ऋषिषु उत्क्रामत्सु अस्माकं को वा ऋषिर्भविता इति। तदा देवाः उक्तवन्तः तर्कः
युष्माकं ऋषिः इति। इतः परं दृष्टिः नाम तर्क एव भवतां दृष्टिः इति। अतः तर्कस्यापि माहात्म्यं वरीवर्ति। तथा वाचस्पतिमिश्रैः स्वभामती व्याख्यानग्रन्थे तर्कः प्रदर्शितः। तर्कः एवं प्रदर्शितः यत् बौद्धानां तदितर नास्तिकानां च मतं यथा निरसनीयं भवति, यथा वा निरसितं भवति, तथा तर्कः प्रदर्शितः, युक्तयः प्रदर्शिताः। पुनः अस्माकं प्रधानसिद्धान्तः न परित्याज्यः। अतः प्रधानसिद्धान्त अपरित्यागपूर्वकं तदितरसिद्धान्तनिरसनमेव अत्र करणीयं, तथा कृतञ्च। अतः भामती व्याख्यानस्य उपादेयता अस्माकं सर्वशास्त्रेषु भवत्येव। एवं वाचस्पतिमिश्रैः वेदान्तस्य अर्थात् अस्माकं शुद्धवेदान्तस्य वा अथवा शाङ्करवेदान्तस्य आलम्बनं गृहीत्वा तद् आधारेण, तद् मूलसिद्धान्तानाम् आधारेण स्वयुक्ति पुरस्सरं ये केचन विचाराः तत्र प्रतिपादिताः, ते विचाराः अधुना भामतीप्रस्थाननाम्ना विलसन्ति। तत्र वाचस्पतिमिश्राणां विचाराः तत्र अप्पय्यदीक्षितैः स्वीकृताः इति मया उक्तम्। अत एव वयं सिद्धान्तलेशसङ्ग्रहस्य प्रथमपरिच्छेदेपि पश्यामः। तत्र श्रवणविधिविषये वा भवतु, वस्तुतः तत्र विधिर्भवति न वा इति विचारः। आत्मावरे द्रष्टव्यः, श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति बृहदारण्यक उपनिषद्वाक्यम्। इत्येतत् श्रुतिवाक्यं संगृह्य यदा विचारः क्रियते तर्हि प्रश्नो भवति यत् आत्मावारे द्रष्टव्यः इति दर्शनं विधीयते इति तु दृश्यते, तर्हि श्रवणमनन निदिध्यासनानि कथं तान्यपि विधीयन्ते? तर्हि एकस्मै प्रयोजनाय सर्वेपि विधेयः कथं? वस्तुतः तत्र विधिः अस्ति न वा इति एवं विधाः शङ्काः भवन्ति। शङ्करभगवत्पादाः अपि ब्रह्मसूत्रभाष्ये एतेषाम् एतादृशवाक्यानां च विचारं कृत्वा ते स्पष्टम् उक्तवन्तः, आत्मावरे द्रष्टव्य इत्यादि वाक्यानि विधिच्छायापन्नानि न तु विधिवाक्यानि। अतः विधिवत् दृश्यमानानि, अत्र विधिर्भवति न वा इति विचारः कर्तव्यः। अप्पय्यदीक्षितेन्द्रैः तथा विचारः कृतः। तत्र एकं विशेषं पश्यामः यत् प्रथमपरिच्छेदस्य अन्ते एव ते येन मतेन स्वमतम् उपसंहरन्ति तन्मतं भामतीकाराणाम्। अतः भामतीकाराणां मतस्य उपादेयता कियती इति वयम् इतः अवगन्तुं शक्नुमः। यतः अप्पय्यदीक्षितेन्द्राः इति स्वयं तादृशाः अपरशङ्कराः, येषां विषये नीलकण्ठदीक्षिताः वदन्ति एकस्मिन् कालखण्डे एवमासीत् यत् अप्पय्यदीक्षितानां ग्रन्थज्ञानम् इत्युक्ते विद्वद् उपाधिः, ग्रन्थ अपरिज्ञानम् इत्युक्ते अविद्वद् उपाधिः इति। अतः ग्रन्थज्ञानाज्ञाने विद्वद् अविद्वद् उपाधि इति नीलकण्ठदीक्षितेन्द्राः अकथयन्। तादृशं महत्त्वम् एतेषां, तादृशं महत्त्वम् अप्पय्यदीक्षितेन्द्राणां। ते अप्पय्यदीक्षितेन्द्राः स्वयमेव वाचस्पतिमिश्राणां मार्गम् अनुसरन्ति इत्युक्ते वयं ततः ऊहितुं शक्नुमः एतादृशानाम् आचार्याणां चिन्तनस्य महत्त्वं, युक्तीनां प्रबलत्वम्। अतः तदेव वयम् अग्रेपि यदा पश्यामः तर्हि तत्र नियमविधिर्वा अपूर्वविधिर्वा परिसंख्याविधिर्वा न भवति इति तु शास्त्रं। यतः तत्र विधिर्न भवति इति अन्ते तत्र निष्कर्षः दर्शितः। तथा भामतीकाराः तेषु तेषु विषयेषु एकक्षणः, यथा मम ब्याटरी लो इति वदति, एकक्षणः। तेषु तेषु विषयेषु स्वकीयं विचारं दर्शितवन्तः। वयं कांश्चन तादृशान् पश्यामः, यथा प्रतिबिम्बवादः, अवच्छेदवादः, अथवा मण्डनमिश्राणामेव इतरे विचाराः अपि सन्ति एव। तत्र तत्र यथा अविद्याविषयकः विचारः, अविद्यायाः आश्रयः कः, अविद्यायाः
तत्र परिमलकाराः भिन्नं वदन्ति, भामतीकाराः भिन्नं वदन्ति। तर्हि इदानीं वयम् आलोकयामः यत् शङ्कराचार्याः ब्रह्ममात्रं पारमार्थिकं सत्यम् इति उक्त्वा एकमेव अद्वितीयं ब्रह्म इति वाक्यं स्वीकृत्य स्वं सिद्धान्तं पर्यस्थापयन्। तदा ब्रह्म एकमेव अद्वितीयम् इत्युक्ते एकमेव अद्वितीयं, तथा सजातीय विजातीय स्वगतभेदरहितं ब्रह्म इति। विजातीयभेदरहितं ब्रह्म इत्युक्ते रामानुजसम्प्रदायेपि चिन्ता नास्ति। सजातीयभेदरहितं स्वगतभेदरहितम् इत्यपि वदति। तर्हि तत्र समस्या, यतः ते वदन्ति ब्रह्म यथा चौलसम्राट् अद्वितीयोऽस्ति भूतले इत्युक्ते अद्वितीयशब्दस्य तादृशः अपरः नास्ति, अर्थात् सजातीयभेदो नास्ति इत्येव। परन्तु विजातीयभेदो भवितुमर्हति, स च जगद्रूपेण वर्तते, अतः जगदपि सत्यम् इति ते तत्र तत्र तथा प्रदर्शयन्ति। तादृशमेकं ब्रह्म इत्युक्ते इदानीं प्रश्नत्रयम् उपतिष्ठति। एकः प्रश्नस्तावत् ब्रह्म सत्यम् इति एकः विषयः, तदितरत् असत्यम् इति एकः विषयः। तदितरत् असत्यम् इत्यत्र इतरत् शब्दाभिधेय विषयद्वयं जगत् जीवश्च। तर्हि तयोः द्वयोरपि कुत्र अन्तर्भावः, सत्ये असत्ये वा इत्यपि प्रश्नो भवति। एतत् सर्वमपि समालोड्य शङ्करभगवत्पादैः एवम् उच्यते यत् एकस्यैव ब्रह्मणः अद्वितीयस्य सत्यत्वात् तदितरस्य अर्थापत्य असत्यत्वं प्रतीयते। असत्यत्वं नाम अप्रतीयमानत्वम् इति वक्तुं न शक्यते, यतः जगत् प्रतीयते, अतः अप्रतीयमानत्वं नास्ति। तर्हि तदितरत् किम् इत्युक्ते शशशृङ्गादिवत् अत्यन्ताभावविषयोऽपि नास्ति, तुच्छमपि नास्ति। तर्हि किमेतत् जगत् इत्यत्र प्रतिपन्न उपाधौ प्रतिषेध प्रतियोगित्वम् इति स्वीक्रियताम्। अतः स्वाश्रयत्वेन अभिमते तत्र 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 तन्निषेध प्रतियोगित्वम् इति। अतः नेति नेति इत्यपि वाक्यं तत्र सम्यक् सङ्गच्छते। तादृशं जगत् यतः सर्वदापि निषेधविषयः इति, अतः तस्य सत्यत्वं स्वीकर्तुं न शक्यते। तर्हि सत्यत्वं नास्ति, असत्यत्वमपि नास्ति, तर्हि कीदृशमिदम्? अतः उक्तवन्तः मिथ्या। तर्हि मिथ्यात्वम् उक्तम्। यदि जगत् मिथ्या, जीवः कः इत्युक्ते जीवः ब्रह्मैव इति जीवस्य ब्रह्मगणे प्रवेशः, अर्थात् जीवो ब्रह्मैव नापरः। यथा सूत्रभाष्ये उच्यते आत्मा च ब्रह्मा आत्मनो ब्रह्मरूपत्वात् इति तत्र तत्र दृश्यते। अतः जीवस्य ब्रह्मता दर्शिता, जगतः मिथ्यात्वम्। तर्हि इदानीं जीव जगत् ब्रह्म इति त्रितयं पुरतः स्थितं। तत्र आचार्याः स्पष्टम् उक्तवन्तः ब्रह्म पारमार्थिकं सत्, जगत् प्रातिभासिकं सत् प्रातिभासिकम्। एतत् जीव इति तत्त्वम्, एतत् तत्त्वं तावत् व्यावहारिकं, क्वचित् प्रातिभासिकमपि। यतः केचन सत्ता तृतीयं स्वीकुर्वन्ति, केचन द्वितीयमेव, तथा एवं प्रसङ्गः। अत्र यदि ब्रह्म एकमात्रं सत्यं सत्पदार्थः, तर्हि जगदिति कथं प्रतीयते, कस्मै प्रतीयते इति अयं विषयः इदानीम् उपस्थितो भवति। जगत् कुतः प्रतीयते, कस्मै प्रतीयते? कुतः इति कारणार्थे स्वीकुर्मश्चेत् कस्मात् इति, कस्मात् कारणात्। तर्हि अविद्या इति किञ्चन तत्त्वं तत्र स्वीकृतं। षडस्माकम् अनादयः तत्र अविद्यापि। तर्हि अविद्यावशात् जगत् प्रतीयते। तर्हि अविद्या कस्य इति इदानीं प्रश्नः। यथा गीताभाष्ये आचार्य शङ्करभगवत्पादैरेव स्पष्टम् उक्तम्, अविद्या कस्य इति प्रश्नोऽयम् अनुपपन्नः। यतः यः पृच्छति तस्यैव इयम् अविद्या इति, यः पृच्छति तस्यैव इयम् अविद्या, अतः प्रश्नोऽयम् अनुपपन्नः इति स्पष्टम्। तर्हि अविद्या, अविद्याश्रयो जीवः इति वक्तव्यम्। तर्हि एषा अविद्या
ब्रह्मणः भिन्ना अभिन्ना वा इति पुनः प्रश्नः। यदि ब्रह्मणः अभिन्ना तर्हि ब्रह्मणि अविद्या इति आगच्छति, भिन्ना इत्युक्ते सद्वितीयत्वं ब्रह्मणः आपतति। अतः उभयदापि उभयतस्पाशा रज्जुरेव भवति अस्माकं स्थितिः। तर्हि कथङ्कारम् इत्युक्ते तदनन्तर आचार्यैः अर्थात् शङ्करभगवत्पाद तदनन्तरकालीन आचार्यैः अस्मिन् विषये विचारः कृतः। तत्र मण्डनमिश्राः ब्रह्मसिद्धौ कांश्चन सिद्धान्तान् अकुर्वन्, तथा सुरेश्वराचार्याः साक्षात् शिष्याः शङ्करभगवत्पादानां तेपि वार्तिकादिषु तथा नैष्कर्म्यसिद्धौ कांश्चन सिद्धान्तान् दर्शितवन्तः। तथा वाचस्पतिमिश्राणां काले शङ्करभगवत्पादानां भाष्यं, ततः वार्तिकादिकं, ततः ब्रह्मसिद्धिग्रन्थः, नैष्कर्म्यसिद्धिग्रन्थः, एवम् एते आकरग्रन्थाः सुस्थिराः आसन्। अतः भामतीकाराः तान् सर्वानपि ग्रन्थान् सम्यक् आकलय्य ततः सारं संगृह्य भामतीग्रन्थं व्यरचयन्। अतः भामतीग्रन्थः इत्युक्ते न केवलं व्याख्यानग्रन्थः, अपि तु प्राचीनानां बहूनाम् आचार्याणां विचारसङ्ग्रहात्मकः ग्रन्थः। अतः एतस्य माहात्म्यम् अधिकं विलसति इति वयं सर्वे जानीमः। भवतां पठनकालेपि अयं विषयः तथा तथा प्रतीतः स्यादपि। एवं मण्डनमिश्राः पूर्वं तावत् ब्रह्मसिद्धिग्रन्थे यान् विचारान् मण्डितवन्तः, तान् विचारान् आदाय वाचस्पतिमिश्रैः स्वविचारः प्रवर्तितः इति। अतएव एकं पक्षं वयं स्वीकुर्मश्चेत् मण्डनमिश्र मत समर्थनार्थं रचितः व्याख्यानग्रन्थः इति। इतोपि एकः विशेषः नाम भास्कराचार्याः आसन् शङ्कराचार्याणां समकालीना वा तदुत्तरकालीनाः आचार्याः, ये च भाष्यम् अचीकरन्, तादृशाः भास्कराचार्याः। ते तावत् भेदाभेदवादिनः। अतः तत्र ते आचार्याणां मतम् उल्लिख्य शङ्करभगवत्पादानामेव मतं ते खण्डितवन्तः। तर्हि वाचस्पतिमिश्राणां पुरतः भास्कराचार्यव्याख्यानमपि भवति। यद्व्याख्यानं शङ्कराचार्याणां व्याख्यानं खण्डयति। अतः वाचस्पतिमिश्राः पुनश्च शङ्करभगवत्पादानां सिद्धान्तम् उपस्थापयितुं, युक्त्या परिपोषयितुम् इदं व्याख्यानं विरचयामासुः इति स्पष्टम्। अतः यथा वयं पश्यामः, अक्षरम् अम्बरान्तधृतेः इति सूत्रम्। अक्षरम् इति ब्रह्म, अम्बरान्तधृतेः अर्थात् आकाशपर्यन्तभूतानां सर्वेषामपि धारणात् इति। सा च प्रशासनात् इति पुनश्च सूत्रं दृश्यते। सा धृतिश्च प्रशासनात्, यस्य प्रशासने गार्गी सूर्याचन्द्रमसो विधृतौ तिष्ठतः इत्यादि वाक्यात् सा च प्रशासनं भवति। अत्र अक्षरमिति शब्दस्य शङ्कराचार्यैः यः अर्थः दत्तः, सः अर्थः न स्वीकृतः भास्कराचार्यैः, पुनश्च तस्य अर्थस्य खण्डनं कृतं। ततः तस्य खण्डनं कृत्वा पुनश्च शङ्कराचार्याणां मतमण्डनं कृतवन्तः भामतीकाराः। एवं तत्र वयं पश्यामः, व्याप्तेश्च समञ्जसम् इत्यत्र द्वितीयाध्याये वा वयं पश्यामश्चेत् भामतीकाराणां विशिष्टा काचन प्रतिभा कथं विलसति इति वयम् अवगन्तुं शक्नुमः। तावत्पर्यन्तं कथं पश्यन्तु, आरम्भे अथातो ब्रह्म जिज्ञासा इति सूत्रस्य अध्यासभाष्यस्यैव तत्र तद्विवेचनकाले एवं स्पष्टमुक्तं यत् जिज्ञासा करणीया न वा इति। अतः जिज्ञासा समर्थनं कथं जिज्ञासा करणीया। भाष्ये यद्यपि विचारः सः प्रस्तुतः यत् एतदर्थम् इयं जिज्ञासा इति, तथापि भामतीकाराः भिन्नया दृष्ट्या गृह्णन्ति। भामतीकाराः वदन्ति, असन्दिग्धे निष्प्रयोजने वस्तुनि जिज्ञासा न संगच्छते, जिज्ञासा न भवति। यदि ब्रह्म जिज्ञासा करणीया तर्हि असन्दिग्धं यदि तत्र सन्देहो भवेत्
तर्हि जिज्ञासा भवेत्। यदि असन्दिग्धमेव वस्तु तर्हि जिज्ञासा कथं कारं? तथा निष्प्रयोजनं भवति चेत् तत्रापि जिज्ञासा न भवति। अतः जिज्ञासा इति सूत्रस्थपदमादाय भामतीकाराः तत्र विचारं प्रास्तुवन् तथा ते वदन्ति, निष्कर्ष इति अन्ते वदन्ति यत् प्रत्यगात्मविषये तथा तथा अर्थात् वक्ष्यमाणरीत्या सन्देहाः सन्ति। प्रत्यगात्मैव अत्र वस्तुतः जिज्ञास्य विषयः, तद्विषये सन्देहाः सन्ति, तत्र सप्रयोजनत्वमपि विद्यते, अतः जिज्ञासा करणीया इति एतावान् भागः वस्तुतः भामत्याः अलङ्कारभूतः। तथा भामतीकाराः तत्र तत्र तान् स्थानविशेषान् चित्वा तत्र स्वकीययुक्त्या बौद्धानां खण्डनं, क्वचित् मीमांसकानां खण्डनं, क्वचित् तदितर तार्किकादीनां खण्डनं कथं दर्शयन्ति इति अत्यन्तं मनोहरं रोचकं भवति। तत्त्वज्ञाने एतस्य व्याख्यानग्रन्थस्य स्थानम् अत्यन्त महत् वर्तते। यतः एतेषां भामती व्याख्यानग्रन्थकारणेनैव खलु तदुत्तरकाले बहवः ग्रन्थाः विरचिषित। यथा अपैदीक्षितानां ग्रन्थः, तदनन्तरं तत्र तन्मतम् अस्वीकुर्वद्भिः आचार्यैः तदितरैः इतरेपि ग्रन्थाः रचिताः। अतः शङ्कराचार्याणां सम्प्रदाये तं सम्प्रदायं सर्वत्र व्यापयितुम् आचार्यैः यः प्रयत्नः कृतः तत्र एकया दृष्ट्या प्रधानग्रन्थः भामतीग्रन्थो भवति इति वयं ज्ञातुं शक्नुमः। एवम् अयं भामतीग्रन्थः। इदानीं शङ्कराचार्यैः जगत् कथम् इत्युक्ते जगत् साक्षात् परब्रह्मणः कार्यमिति वक्तुं न शक्यते। अन्यस्य कार्यम् इति वक्तुम् अन्यद्नास्ति, यतः एकमेव अद्वितीयं ब्रह्म। तर्हि जगत् कुतः जातम्? एतत् प्रकृतिश्च प्रतिज्ञादृष्टान्त अनुपरोधात् इत्यत्रापि चर्चितं। तत्र प्रकृतिश्च इति ब्रह्मणः एव निमित्त उपादानकारणत्वेन तत्र स्वीकृतं। परन्तु पश्यन्तु, ब्रह्म वस्तुतः कारणं भवति किम्? कारणकार्यभावे द्वितीयम् आवश्यकं खलु। तर्हि अत्र समस्या का इत्युक्ते, शङ्कराचार्याः यदा ब्रह्म उपादानम् इति वदन्ति तदा तेषां दृष्टौ ब्रह्म मृदिव उपादानम् अस्ति इति मतं नास्ति। यदा घटस्य उपादानकारणं मृत्, अतः यदा घटः निर्मीयते तत्र मृदपि भवति। ब्रह्म जगत्कारणम् इत्युक्ते यदा जगत् दृश्यते प्रतीयते तदा ब्रह्म तत्र अस्ति इति दर्शयितुं न। तर्हि कथं? तर्हि यथा रज्जुः सर्पभ्रमस्य उपादानकारणं तथा इदमेव विवर्त उपादानकारणमिति। तथा ते ब्रह्म एतस्याः सृष्टेः अथवा एतस्य जगतः उपादानकारणमिति दर्शितं। वस्तुतः सृष्टिः इति अस्ति न वा इत्यपि विषयः आगतः। सृष्टिः अस्ति इति वदन्तः आचार्याः किं दर्शयन्ति? आत्मनः आकाशसम्भूतः आकाशाद् वायुः इत्यादि उपनिषद्वाक्यं दर्शयन्ति। तथा तत्तेजो असृजत इत्यादि छान्दोग्यवाक्यमपि दर्शयन्ति। तथा ते वदन्ति ब्रह्म जगत्कारणं, सृष्टिरस्ति। अपरे वदन्ति सृष्टिर्नास्ति, यतः एकमेव अद्वितीयम्, अतो अन्यदार्तं, नेह नानास्ति किञ्चन इत्यादि वाक्यैः ब्रह्म भिन्न विषयस्य अर्थात् अभ्युपगत विषयस्य सर्वदा मिथ्यात्वं वदन्ति। अतः सृष्टिर्नास्ति इति। अतएव माण्डूक्योपनिषदि अजातवादोऽपि प्रस्तुतः। तत्र शङ्करभगवत्पादाः भाष्ये कथयन्ति यत् सृष्टि प्रतिपादकवाक्यानां न सृष्टौ तात्पर्यम् अपितु ब्रह्मणि। तदेव वेदान्तपरिभाषायामपि आगच्छति। कथं? तर्हि ते वदन्ति एकमेव अद्वितीयं ब्रह्म इत्युक्ते द्वितीयरहितत्वम् इति वक्तव्यं। द्वितीयस्य ज्ञानाभावे तद् रहितत्वमपि न ज्ञायेत। अतः द्वितीयं किमित्युक्ते
एतदिति दर्शयित्वा एतद् ब्रह्मण एतद् ब्रह्मणिन इति वक्तव्यं भवति, तथा तैः दर्शितम्। तर्हि एतादृशं यदि विवर्तरूपेण जगज्जातं तर्हि विवर्तः कथं भवति? तत्र शङ्करभगवत्पादाः अध्यासः इति एकं दर्शितवन्तः। अतस्मिंस्तद्बुद्धिः इति, अथवा अन्यत्र अन्यधर्मावभासः इति। तर्हि अन्यत्र अन्यधर्मावभासः अथवा परत्र पूर्वदृष्टावभासः, अतस्मिंस्तद्बुद्धिः इति, एतत् सर्वमपि अध्यासस्य लक्षणं, विवर्तस्य लक्षणं। तत्र अध्यासः कथं भवति? अर्थात् रज्जौ सर्पभ्रमः कथं भवति? एकं तावत् रज्जु अज्ञानेन सर्पविक्षेपणेन। अतः द्वयमस्ति अत्र, एकम् अधिष्ठानस्य अज्ञानम्, अपरं तावत् अपरस्य विक्षेपणम्। अतः द्वयं स्वीकृत्य प्राचीनाचार्यैः किमुक्तं? यत् ब्रह्म यदा जगत्कारणम् उच्यते साक्षात् जगत्कारणं न भवति, अतः तत्र माया काचित् स्वीकर्तव्या। तस्याश्च मायायाः एवम् आवरणशक्तिः विक्षेपशक्तिः इति शक्तिद्वयं भवति इति वक्तव्यम् आपतत्। तर्हि तत्र यदा माया अज्ञानं यत्किमपि स्वीक्रियते तद् अज्ञानं ब्रह्मणो भिन्नं न वा, तद् आश्रयः ब्रह्म न वा इति विषयो भवति। यदविद्याविलासेन भूतभौतिकसृष्टयः इति धर्मराज अधुरीन्द्रैः वेदान्तपरिभाषारम्भे उक्तं। यदविद्याविलासेन, यद् अविद्या इत्यत्र समासे यद्विषयक अविद्या इत्येव वक्तव्यम्। अर्थात् यद् अज्ञानेन भूतभौतिकसृष्टयः इति, तत् यच्छब्देन ब्रह्म परामृश्यते, अतः ब्रह्माज्ञानेन सर्वमिदं सत्यमेव प्रतिभाति इति। अतः अज्ञानमिति वक्तव्यं। यदि ब्रह्मज्ञानं भवति तर्हि तदितरत् कथं वा प्रतिभासेत? अतः ब्रह्म इति एकं, तदितरत् अज्ञानेन भासते इति। अस्तु, तत्र अज्ञानस्य अर्थात् अविद्यात्मकस्य, अविद्या वा भवतु अज्ञानं वा भवतु, तस्य आश्रयः कः, विषयः कः इति एकः विचारः आगतः। तदा मण्डनमिश्राणां मतमेव अवलम्ब्य भामतीकारैः एकः सिद्धान्तः दर्शितः। ते वदन्ति अविद्यायाः आश्रयः जीवः, विषयस्तावत् ब्रह्म। अतः तत्र भेदं दर्शयन्ति। अविद्या कुत्र भवति? जीवे भवति। किं विषयका भवति? ब्रह्मविषयिणी भवति इति तत्र आश्रय विषय भेदं दर्शयन्ति भामतीकारः। तथा एतत् किमर्थं पृथक्तया उच्यते इत्युक्ते तदनन्तरकाले अस्मिन् विषये मतभेदोऽपि आगतः, मतभेदः उक्तः। तथा कथं मतभेदः आगतः इत्युक्ते, यथा मया उक्तं विवरणप्रस्थानमिति अपरमपि अस्ति खलु। विवरणप्रस्थाने भामतीप्रस्थानात् पृथक् किञ्चित् स्वविचारम् उपदर्शयद्भिः आचार्यैः विवरणप्रस्थानमपि आरब्धं। तत्र तावत् ब्रह्मैव अविद्याश्रयः अविद्याविषयश्च इति तत्र जीव ब्रह्म अभेदमेव ते स्वीकृत्य तथा कृतवन्तः। तथा एकम्, अविद्या एका अनेका वा इत्यपि विषयो भवति। तर्हि तत्र भामतीकाराः वदन्ति यावन्तः जीवाः तावत्यः विद्याः इति एकः विषयः। भामती व्याख्याने तत्र तत्र एते विचाराः तथा मण्डिताः। अतः सर्वेपि विचाराः संग्रहणीयाः, एकत्र दर्शनीयाः। तर्हि तेषां कांट्रिब्यूशन् इति वयं वदामः। तेषां विशिष्टं किं, वैशिष्ट्यं किमिति अस्माकं सम्यक् ज्ञानं भवति। तथा ते वदन्ति अविद्या एका अनेका इत्युक्ते एकैव, अनेका कथम् इत्युक्ते प्रतिजीवं सा भिन्ना। तथा विवरणकाराः न स्वीकुर्वन्ति इति अन्यत्। पुनश्च जीवः कः इत्यपि प्रश्नो भवति। अद्वैतवेदान्ते अस्मिन् विषये महान् विचारः कृतः। जीवः कः? केचन वदन्ति अंशः, अंशो नाना व्यपदेशात् इति। क्वचित् आभास एव च, तदपि स्वीकृतं। केचन वदन्ति आभासः, केचन वदन्ति अंशः, केचन वदन्ति प्रतिबिम्बरूपेण स्वीकुर्वन्ति जीवं। तत्र अवच्छेदवादं पुरस्कुर्वन्ति इमे आचार्याः। भामतीकाराणां
जीवसन्दर्भे विचारः नाम अवच्छेदवादः, अर्थात् अन्तःकरणावच्छिन्नचैतन्यम् इति अवच्छेदः कश्चन स्वीकृतः। परन्तु विवरणप्रस्थाने ततः किञ्चित् पृथगेव किञ्चित् स्वीकृतं। तैरुक्तं वस्तुतः अवच्छेदः न प्रतिबिम्बः इति। अर्थात् यदि बिम्बभूतं चैतन्यम् ईश्वरः, तत् प्रतिबिम्बभूतं चैतन्यं जीवः। परन्तु शास्त्रसिद्धान्तलेशसङ्ग्रहे एतेषां विचारः कृतः। तैरुक्तम्, अरे यदि प्रतिबिम्बम् इति जीवं स्वीकुर्मः, बिम्बम् ईश्वरं स्वीकुर्मः, तर्हि शुद्धचैतन्यं किं भवेत्? केवलम् ईश्वरपर्यन्तं गत्वा त्यजामश्चेत् तद् उपरि वर्तमानं शुद्धचैतन्यं किं भवेत्? अतः केषाञ्चन आचार्याणां मतं यत् ईश्वरः जीवः उभावपि प्रतिबिम्बभूतौ, बिम्बभूतं शुद्धचैतन्यं। तर्हि समस्या यत् यदि ईश्वरः जीवश्च प्रतिबिम्बभूतौ, तर्हि प्रतिबिम्ब इति उपाधिवशात्, तर्हि उपाधिगतदोषाः उभयत्रापि आगच्छेयुः। तर्हि यथा जीवे तथा ईश्वरेपि, यथा जीवे सर्वेपि दोषाः प्रसज्येरन् तथा ईश्वरेपि। अतः ईश्वरः प्रतिबिम्बं न, ईश्वरः बिम्बमेव इति अपरे आचार्याः वदन्ति इति कश्चन महान् प्रतिबिम्बवादः, अवच्छेदवादः इति एते वादाः शास्त्रसिद्धान्तलेशसङ्ग्रहे दर्शिताः। केचन वादाः सिद्धान्तबिन्दौ तद्व्याख्याने च दर्शिताः। सिद्धान्तबिन्दुरिति मधुसूदनसरस्वतीनां ग्रन्थः, तद्व्याख्याने अत्यन्तम् उपकारी व्याख्यानं नाम नारायणतीर्थानां नारायणी व्याख्यान इति। तदवलम्ब्य गौडपादाचार्य अर्थात् गौड ब्रह्मानंद सरस्वती महोदयैः व्याख्या रचिता लघुचन्द्रिका इति। परन्तु तत्र वयं पश्यामः मूले केचन वादाः प्रस्तुताः। तेषां वादानां मूलं भामतीग्रन्थे, विवरणग्रन्थे तत्र तत्र दृश्यन्ते। एवम् एकया नवीनया दृष्ट्या अद्वैतदर्शनस्य प्रमुखान् विचारान् आदाय तत्र स्वयुक्त्या तेषां संशोधनं कृत्वा भामतीकारैः किञ्चन प्रस्थानमेव दर्शितं। यत् प्रस्थानम् अवलम्ब्य तदुत्तरकाले बहुभिराचार्यैः बहवः ग्रन्थाः रचिताः। एवं वयं स्वीकुर्मश्चेत् तत्र भामतीकाराणां वैशिष्ट्यम् अस्माभिः ज्ञातुं शक्यते। तथा इतोपि एकः महान् विषयः इत्युक्ते निदिध्यासनस्य स्थानं। यदि आत्मा द्रष्टव्यः इति वाक्यम्, आत्मनः दर्शनं करणीयम् इति उपदेशः, कथं करणीयम् इति जिज्ञासायां श्रवणेन मननेन निदिध्यासनेन। श्रवणं तावत् वेदान्तवाक्यानाम् अद्वितीय ब्रह्मणि तात्पर्य अवधारणं, ततः मननं, पुनः पुनः अनुशीलनम् अनुचिन्तनं, ततः निदिध्यासनम्, अत्र मनसः निवेशनम् इति त्रितयम्। अत्र प्रश्नो भवति, यदि श्रवणमेव सर्वोपकारकं अर्थात् आत्मज्ञान संपादकं, तर्हि मननं निदिध्यासनम् इति उभयं व्यर्थं स्यात्। तर्हि श्रवणं मननं निदिध्यासनम् इति त्रितयं खलु दर्शितं। तर्हि एकैकस्य विशिष्टं किञ्चित् प्रयोजनं भवति, कार्यं भवति इति स्वीकर्तव्यं। श्रवणेन किमपि भवति, मननेन किमपि भवति, निदिध्यासनेन किमपि भवति इति वक्तव्यम्। अत्र किमुक्तं, श्रवणेन अभावनात्मक दोषः गच्छति। अभावना इति दोषः अर्थात् ब्रह्म अथवा आत्मा इति तद्विषये अभावनमिति कश्चन दोषः आगतः। मनसः अभावनमेव अस्ति, भावना एव न जाता। तत्र श्रवणे कृते सः दोषः व्यपगतो भवति, ब्रह्मविषयकं न्यूनातिन्यूनं भावनं भवति इति। परन्तु भावना मात्रेण ब्रह्म साक्षात्कारो न भवति, यतः तत्र किम् अपेक्षितं? वस्तुतः तत्र निर्धारणम् अपेक्षितं। ब्रह्म श्रवणेपि जनानां किं भवति? तद्विषयक विपरीतभावनाः भवितुम् अर्हन्ति। यथा ब्रह्म कीदृशम् इत्युक्ते सगुणं निर्गुणं वा, है न? एवं रीत्या
तत्र विपरीतभावनाः भवन्ति। विपरीतभावनाः भवन्ति चेत् किं भवति इति अध्यासभाष्ये अन्ते शङ्करभगवत्पादैः उक्तं खलु, यत् यत्किञ्चित् प्रतिपद्यमानः अनर्थं प्रतीयात् निःश्रेयसात् विहन्येत इति वाक्यमुक्तं। तथा विपरीतभावनाः भवन्ति चेत् तत्त्वं न गृह्णाति बुद्धिः। अतः विपरीतभावनाः निरसनीयाः। कथम् इत्युक्ते मननेन। मननम् इति अद्वितीयवस्तुनि पुनः पुनः अनुचिन्तनम्। तत् मनसि पुनः पुनः आनीयते चेत् युक्त्या। अत एव उदयनाचार्याः वदन्ति न्यायचर्चेयम् ईशस्य मननव्यपदेशभाक् श्रवणान्तरागता इति। तर्हि मननम् इति युक्तिद्वारा तस्य ज्ञेयपदार्थस्य संस्थापनं बुद्धौ। तन्मननं तदुत्तरं निदिध्यासनं भवति। निदिध्यासनमिति मयोक्तं तत्र सजातीय प्रत्यय प्रवाहः करणीयः, विजातीय अनन्तरित सजातीय प्रत्यय प्रवाहः करणीयः इति। अर्थात् ब्रह्म विषयकमेव चित्तं भवति, चित्तवृत्तिः प्रवहति, तर्हि निदिध्यासनमिति। अत्र समस्या का इत्युक्ते यदि श्रवणेनैव तत्फलं सिद्ध्यति तर्हि मनननिदिध्यासने व्यर्थे। यदि श्रवणेन किञ्चित् साध्यते तर्हि मननेन किञ्चित् निदिध्यासनेन किञ्चित् इति वक्तव्यं भवति। तत्र भामतीकाराः स्पष्टं कथयन्ति यत् निदिध्यासनम् इति अन्तिमं ब्रह्मसाक्षात्कारे येन ब्रह्मणः पारोक्षदोषः व्यपहन्यते, तत्र च ब्रह्म साक्षात्कारो भवति, अपरोक्षज्ञानं भवति। अतः निदिध्यासनमिति एतेषां मतम्। अपरे तावत् श्रवणेनैव भवति। यदि योग्यता भवति तर्हि श्रवणेनैव ब्रह्म साक्षात्कारो भवति इति अपरैः आचार्यैः उच्यते। एवं रीत्या अस्माकं भामतीकाराः तत्र तत्र अर्थात् स्वव्याख्यानग्रन्थे यथावश्यकं तत्र तत्र प्राचीनाचार्याणां मतानि उद्धृत्य स्वयुक्त्या सम्पोष्य शङ्करभगवत्पादानाम् अद्वैत सिद्धान्तं समलं कार्षुः अर्थात् समलं कृतवन्तः इति अस्माभिः वक्तव्यम्। अतः भामतीकाराणां भामती ग्रन्थस्य अध्ययनं तथा तु न्यायवार्तिकतात्पर्यटीका इत्यादि ग्रन्थाः सन्ति, परन्तु तादृशग्रन्थानाम् अध्ययनेन अस्माकं शङ्करभगवत्पादानां हृदयावगमने कष्टं न भवेत्, हृदयावगमनं सुलभं भवेत् इति अयं कश्चन प्रयासः अस्माकं संस्थानेन विहितः। तत्र परम आदरणीयाः अस्माकं सर्वेषामपि आचार्याः रामचन्द्रभट्टमहोदयाः प्रमाणं। ते अत्यन्त सुचारुरीत्या एतादृश व्याख्यानानि आयोजयन्ति। तत्र च महाबलेश्वर मट्टमहोदयाः इतरे च तत् सहकारकाः अपि सन्ति। वस्तुतः अयं विषयः कथं भवति इत्युक्ते सूर्यस्य कृते उल्कादर्शनमिव। क्व वाचस्पतिमिश्रः क्व च मादृशः अल्पधीः, तथापि आचार्याणाम् आदेशमेव शिरसा वहता मया इदं किञ्चन मम बुद्धिमान्द्यं प्रकटीकृतमिति पश्यामि। यतः वाचस्पतिमिश्राणां व्याख्यानं सम्प्रदाये तावत् अत्यन्तं गभीरम्, अत्यन्तं दुरवगाहं दुरूहं, तथापि यथाशक्ति आचार्याणां कृपया वयं तत्र प्रवर्तामहे। अतः भवन्तः सर्वेपि भाग्यवन्तः इति भावयामि यत् अद्य अक्षयतृतीया दिवसे भामतीकाराणां पवित्रकार्यस्य संस्मरणं मयापि कारितम्। अतः अहं पुनश्च आधमर्ण्यं प्रदर्शयामि। मया यथाशक्ति कृतमिदं क्षम्यतामिति नमस्करोमि। नमांसि भूयांसि। आचार्येभ्यः धन्यवादाः। भामत्याः प्रसन्नतां गाम्भीर्यं च उद्बोधितवद्भ्यः आचार्येभ्यः धन्यवादाः समर्प्यन्ते। इदानीम् अध्यक्षान् रामचन्द्रभट्टान् स्ववचोभिः अनुगृह्णन्तु इति प्रार्थयामि। ॐ अनिर्वाच्या विद्याद्वितीय जीवस्य प्रभवतो यदनिरतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्म अपरिमितसुखज्ञानमृतम्। मान्यानां कुलपतिवर्याणां
मधुसूदनपेन्नमहाभागानाम् अद्यतनीनं प्रवचनं प्रकृष्टं वचनं निगमनस्थानीयं जातम्। प्रतिज्ञा क्रियते कैश्चित्, हेतवः प्रदर्श्यन्ते कैश्चित्, प्रतिज्ञा हेतुः तदनन्तरम् उदाहरणम् उपनयः निगमनम्। यतोहि नैयायिक अग्रसरः असंख्येय संख्यः अमर्यादित मीमांसकः अनिर्वचनीय शक्तिशाली वेदांती तथापि न दंती सर्व समन्वयकारः मत समन्वयः दृष्टि समन्वयः भाव समन्वयः नानाविध समन्वयाः उच्यन्ते शंकर भगवत्पादानां विषये तथैव वाचस्पतेः विषयेपि तथा भावयितुं शक्नोमि। अतः मथितार्थः लब्धः संकलितार्थः प्राप्तः निष्पीडितार्थः आत्मसात्कृतः वयं सर्वे गुरुकुलीय पथिकाः प्राप्त प्राप्तव्याः विदित वेदितव्याः ज्ञात ज्ञातव्याः इतः परं गम्य गन्तव्याः भवेयुः। गन्तव्यमस्ति, गम्यं प्राप्तव्यमस्ति, गतगन्तव्यत्वं सुलभं न। दीर्घकाल निरंतर सत्कार आसेवितत्वे साध्यते। अतः तत्र भवतां सकाशात् प्रेरणां प्राप्तवन्तः अस्माकं सर्वे गुरुकुलीय बान्धवाः इति भावयामि। भवतां ज्ञानरश्मेः उपयोगाय अस्माकम् आचार्यगणः अन्तेवासिगणः जिज्ञासुगणः सर्वदा सन्नद्धो भवति। भवन्तः स्वयं वेदान्तशास्त्रे तथा अकुण्ठित संचाराः इति मया प्रतिफलम् अनुभूतम्। अतः अस्माकं गुरुकुलपक्षतः यस्याः संस्थायाः यस्य संस्थानस्य आध्यक्षमिति मयि आरोपितं जनसेवा विश्वस्तमण्डलीतः तत्पक्षतः अहम् आधमर्ण्यं मदीयवचसा प्रकटयितुम् अमन्दमानन्दं विद्ये भवतां सान्निध्यं भूयो भूयः प्राप्यतां। येन च उपकृताः भवन्तु अस्मत् आचार्यगणः उपकृतो भवतु इति भावयन् मामकीनं वचनम् अत्र अहं समापयामि। ओम स्वस्ति। आचार्येभ्यः धन्यवादाः। अस्यां कार्यशालायां बह्व्यश्च छात्राः भागम् ऊढवन्तः। अद्य भवती कार्यशालायाः विषये स्व अभिप्रायं प्रकटयन्तु इति कश्चन प्रार्थयामि। तत्र वी सुब्रह्मण्यन् महोदयः वर्तते, स्वाभिप्रायं प्रकटयतु इति प्रार्थयामि। श्रीमन्तः पुष्कराचार्याः अत्यन्तं प्रेम्णा अस्मान् पाठितवन्तः। तेषां पाठनशैली तु सर्वैः अनुसरणीया श्लाघनीया च वर्तते इति मम अभिप्रायः। एते कक्षारम्भे पूर्वतनपाठस्य संक्षेपपरिचयं कृत्वा अद्यतनपाठस्य सामान्यरूपेण परिचयं कुर्वन्ति प्रथमतः। ततः पश्चात् साक्षात् पङ्क्तिपठनात् पूर्वं तत्रत्य विषयं सरलया रीत्या उक्त्वा वाक्यं पठित्वा समन्वयमपि कुर्वन्ति। अनेन क्रमेण छात्राणाम् अवगतिः सम्यक् भवति इति प्रत्यक्षतया वयं अनुभवामः। सर्वत्र तैः नामूलं किञ्चिदुच्यते न अनपेक्षितं च इति रीत्या एव बोधनक्रमः तेषां भवति इति तदपि प्रत्यक्षतया अस्माभिः दृष्टः। यत्र क्लेशः अनुभूयते छात्रैः तदपि तैः अवगम्य अधिकप्रयासेन विषयावबोधने यत्नः क्रियते इत्यपि सर्वैः अनुभूतः एव। मया इदम् अनुभूतं यत् भामती ग्रन्थे
यत्र पूर्वमीमांसाविषयः दृष्टान्तेन वा सञ्चारेण वा आनीतः तत्र अधिकः क्लेशः छात्रैः अनुभूयते इति। तस्मात् येषां मीमांसाशास्त्रे परिचयः अपेक्षित रीत्या न भवति तेषामेव क्लेशः भवति इति अनुभूतम् इदमपि अनुभूतं मया। अन्ते यद् उच्यमानम् अस्ति तदा तदा अस्यां कार्यशालायां परीक्षा अपि कृता वर्तते। छात्राणाम् अवगतिः कथं आसीत् कथं भवति इति तस्य परीक्षणार्थं टेस्ट् पेपर् अपि दीयते। तेन कारणेन सर्वैः पाठनसमये अति अवधानम् अपेक्षते इति कृत्वा तदपि कार्यशालायाः अङ्गत्वेन स्वीकृतः अस्ति इति मया चिन्त्यते। अन्ते अस्याः कार्यशालायाः आयोजकाः ये सन्ति, संस्था या अस्ति, सर्वेभ्यः अपि धन्यवादान् समर्पयामि मम पक्षतः। इदानीं विरमामि। नमांसि सर्वाभ्यः। धन्यवादाः। एवम् अंकुर नागपाल महोदयान् प्रार्थयामि स्वाशयं प्रकटयन्तु इति। ओम नारायणाखिल गुरो भगवन् नमस्ते। नमः सदसे सदस्पतिभ्यश्च। वेद विज्ञान शोध संस्थानेन समायोजितायाः सारस्वत ग्रन्थाध्ययनमालायाः आदिम पुष्पत्वेन लब्धपूर्णतायाः अस्याः चतुस्सूत्र्यन्त भामती पाठशृङ्खलायाः समापनावसरे मामकेन पद्यचतुष्टयेन अस्मदाचार्यवर्य श्रीमत्पुष्कर शर्म गुरुभ्यः अन्येभ्यश्च समुपस्थितेभ्यः विद्वद्भ्यः हार्दभाव निवेदन मुखेन धन्यवादान् वितीर्यन्ते मया प्रणतिपुरस्सरम्। पुरा ह्यभाषी कृपयोपदेशी पश्चात् परिव्राड गुरुर्बभूव ससाम्ब मूर्तिर्भगवान् कृपालुः ज्ञानान्मदज्ञानमपाकरोतु। स्मृत्वा शङ्करदेशिकेन्द्र चरणा विद्याततेर्ध्वंसकौ नत्वा श्रीमधुसूदनं कविवरं श्रीरामचन्द्रं गुरुम् आचार्यौ विदुषाम्बरौ श्रुतिसरित्स्नानैकदक्षौ प्रभु कश्चिच्छङ्कर किङ्कुरुङ्कुरवरः भावं ब्रवीमीह मे। श्रीमत्पुष्कर शर्म देशिकवरो वाचस्पतेर्विग्रहो यद्वाचा ननु भामती सुरनदी लब्धा मनः पावनी यत्प्राप्तं च ततो मयात्थ महतोऽस्मिन्मास षट्के गुरोस्तत्सर्वं सफलीभवत्विति हृदा सम्प्रार्थ्यते श्रद्धया। अस्मन्मनः कश्मलध्वान्तपण्डिता श्रीशङ्कराचार्य कवित्वमण्डिता येयं जगन्नाथमताध्वगा नघा भूयात् सदानन्दप्रदा जगत्त्रये। धन्यवादाः। गद्यपद्यैः सर्वं निबद्धं भवद्भिः। महती कृपा कृता आचार्य। गद्यपद्यैः भावः अत्यन्तं नितान्तं सम्यक् प्रकटीकृतः। सत्यं सर, सत्यं बहु सुन्दरम्, अत्यन्तं रमणीया रचना। अनुगृहीतोऽस्मि आचार्य। सुन्दरम्। देवव्रत पण्डा महोदयान् प्रार्थयामि स्वाशयं प्रकटयन्तु इति। हरिः ओम्। श्री गुरुभ्यो नमः। अहं देवव्रतपण्डा आयुर्वेदचिकित्सा माहे पुदुचेर्यां सहायक अध्यापकरूपेण कार्यं कुर्वन् अस्मि। के.ई. धरणीधरन् आचार्याणां शिष्यः एव। मधुसूदन पेन्ना महोदयान् तथा रामचन्द्र आचार्यान् प्रणमामि। नवेम्बर् मासान् आरभ्य अप्रिल् मासपर्यन्तम् इयं भामती कार्यशाला प्रचलिता आसीत्। अस्याः सारस्वत ग्रन्थाध्ययनमालान्तर्गतः वाचस्पतिमिश्रविरचिता भामती इति कार्यशालायाः आयोजकानां कृते
उपकारस्मरणाय कृतज्ञताज्ञापनम् अवश्यं करोमि अहम्। अस्याः कार्यशालायाः सूत्रधाररूपेण कार्यं कुर्वाणेभ्यः समुचितसमये सूचना दत्तेभ्यः तस्मिन् एव दिने यूट्यूब् मध्ये पाठः प्रेषणेभ्यः आचार्येभ्यः भोजराजमहोदयेभ्यः अथर्वमहोदयेभ्यः नचिकेतामहोदयेभ्यः सविनयं सश्रद्धं कृतज्ञताम् आविष्करोमि। चतुस्सूत्री भामती इति ग्रन्थस्य अक्षरशः पाठनं महदिदं कार्यं किमपि पाण्डित्यं विना कर्तुं न शक्यते। अतः अक्षरशः भामती इति ग्रन्थान् पाठयित्वा भामती कक्षायाः आद्यतः कक्षा समापनपर्यन्तम् अस्मान् अनुगृहीतवद्भ्यः अस्माकम् आचार्यवर्येभ्यः शिष्यवात्सल्यपरिपूर्णेभ्यः स्मितपूर्वभाषिभ्यः सहृदयेभ्यः डॉक्टर पुष्करदेव पुजारी महोदयेभ्यः चरणकमलयोः श्रद्धया शिरोन्नति प्रणामेन हार्दिकीं कृतज्ञतां साञ्जलिबद्धं नमोवाकं च समर्प्य आत्मानं कृतार्थयितुम् इच्छामि। वस्तुतः आचार्याणां पाठनशैली अद्वैतभाषायाम् उच्यते चेत् विलक्षणम् एव आसीत्। यद्यपि कक्षा समापनजाता तथापि आचार्याणां शब्दः इतोपि तदेव सार्धषट्वादने कर्णविवरे ध्वनितः वर्तते। यद्यपि भामती क्लिष्टा तथापि आचार्याणां पाठने सरला एव अनुभूता। प्रथमं व्याख्यानं कृत्वा अनन्तरं तस्य पङ्क्तिशः अन्वयं दत्वा यदा पाठयन्ति तत्तु अस्माकं कृते अवबोधने सहायः आसीत्। अतः आयोजकानां कृते एका प्रार्थना वर्तते यत् अग्रे अपि ग्रन्थस्य पाठः भवतु एवं एते एव आचार्याः अस्मान् पाठयन्तु इति विनिवेद्य विरमामि। हरिः ओम्। श्री गुरुभ्यो नमः। अहं सिञ्चना मैत्रेयी गुरुकुलस्य छात्रा। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। तत्र तावत् षण्मासं यावत् सारस्वतग्रन्थाध्ययनमालायाः प्रथमकुसुमत्वेन या आयोजिता भामती चतुस्सूत्री कार्यशाला, तस्यां कार्यशालायां मम कीदृशः अनुभवो जातः इति किञ्चित् वक्तुमीशे। षण्मासं यावत् कार्यशाला आयोजिता इति कृत्वा नित्यपाठस्य एव अनुभवोऽयं। मया अन्याः अपि कार्यशालाः श्रुताः सन्ति। तत्र 10 दिनेषु 7 दिनेषु वा एकस्य ग्रन्थस्य पङ्क्तिशः अध्ययने यत्नः कृतः, किन्तु शास्त्रशिशुस्थानीयैः अस्माभिः क्लेशस्तु अनुभूतः एव। किन्तु प्रकृते षण्मासं यावत् कार्यशाला आसीदिति प्रथमोऽयं प्रमोदस्य विषयः। अपि च इयं कार्यशाला या विद्यते तस्यां भागभाक्त्वं मम आसीदिति स्वात्मानं धन्यं मन्ये। अन्ये ग्रन्थाः ये सन्ति, सिद्धान्तलेशसङ्ग्रहादिग्रन्थाः, तेषाम् अध्ययनावसरे भामती पङ्क्तयः उल्लिख्यन्ते स्म। तेषाम् अध्ययनावसरे आचार्याणां पाठश्रवणेन च भामती अध्येतव्या इति इच्छा बहु पूर्वमेव उत्पन्ना। तत्र सुकृतवशात् इयं कार्यशाला वेदविज्ञानशोधसंस्थानं कर्णाटकसंस्कृतविश्वविद्यालयः इति संस्थाद्वयस्य योगदानेन आरब्धा। अन्येषां ग्रन्थानाम् अध्ययनस्य फलत्वेन भामत्यां विद्यमानाः विचाराः अवगम्यन्ते स्म इति मन्ये। अपि च पुष्कराचार्याणां पाठनशैली मम सुपरिचिता एव। कमपि क्लिष्टमंशं सुललिततया छात्राणां सुखबोधो यथा स्यात् तथैव पाठयन्ति। अयमनुभवः अस्यामपि कार्यशालायाम् अनुवृत्तः। संस्कृतभाषापि तेषां सरला एव आसीदिति कृत्वा प्रविविक्षूणापि सौकर्यम् आसीत् कार्यशालायामिति मन्ये। तथैव सर्वेषां विदुषाम् अन्तेवासिनः भूत्वा यद्यपि वयम् अध्ययनं कर्तुं न शक्नुमः, तथापि तन्त्रज्ञानवशात् आन्लैन् कार्यशाला अध्ययनसौकर्यं जनितवती। तदा विशेषोपन्यासाः ये आसन् ज्येष्ठानां विदुषां, ते च उपन्यासाः अस्माकं ज्ञानवर्धने महत् साहाय्यं कृतवन्तः। अपि च आन्लैन् इति कृत्वा कदाचित् मनः चञ्चलं भवितुमर्हति। रेकार्डिङ्ग्स् प्राप्यन्ते खलु इति बुद्धिरपि उदीयात्। एवं छात्राणां हृदयं ज्ञात्वा ये आयोजकाः आसन् ते प्रत्येकस्मिन् वासरे वर्कशीट् यच्छन्ति स्म। तदपि अस्माभिः कथं पाठः श्रुतः इत्यस्मिन् अंशे मानदण्डत्वेन तिष्ठति स्म। समीचीनतया पाठः यथा श्रोतव्यः तथा साहाय्यं
साहाय्यं कृतवन्तः ते। एवं रूपेण एषा कार्यशाला छात्राणां बहु उपयोगकरी आसीत्। अस्यां कार्यशालायां ममापि भागभाक्त्वमिति स्वात्मानं धन्यं मन्ये। एवमेव अन्याः अपि कार्यशालाः आयोजयन्तु। सारस्वतग्रन्थाः ये सन्ति तेषां सौकर्ये अध्ययनसौकर्यं जनयन्तु इति सर्वान् आयोजकान् प्रार्थये। इतिशं धन्यवादाः। सुहृद्वरः पुष्करः तथा शास्त्रलोके अद्वैतभावेन गुरुकुलस्य कार्यकलापे अपि ऐकात्म्यभावेन वेदान्तलोके विभ्राजमानः सर्वेषाम् अस्माकम् अभिमानपात्रभूतमास्ते। एवं प्रेरणा स्रोतः गांगं पयः यथा तथा समुद्ररत्नरूपेण परिणामं भजतामित्यपि परमात्मानं प्रार्थयामि। जलं तु समुद्रं यथा गच्छति तत्र तत् रत्नायते, न केवलं लवणकणायते। अतः तदीय प्रेरणा निरंतर प्रवाहशीला भवतु। सः स्वयं वंशतः स्वकीय वंश परंपरातश्च प्रेरितः अस्मिन् मार्गे गच्छन्नस्ति। न केवलं आम्नायपीठीयाः पवित्रात्मानः प्रातस्मरणीयाः ये तत्रत्य शृंगेरी पीठीय महासन्निधानं यदस्ति ततः अपि अनुगृहीतः स्वकीय छात्रावस्थायामेव इत्यपि अभिमानास्पदमिदम्। अतः वर्धताम् अभिवर्धतां सः वर्धताम् अभिवर्धतां शास्त्रश्रीः इति भगवन्तं प्रार्थयामि। ओम्। एवं कार्यक्रममिमं समागत्य अस्मान् उद्बोधितवद्भ्यः श्री मधुसूदनपिन्नामहोदयेभ्यः धन्यवादान् समर्पयामि। एवम् अत्र आध्यक्षमूढ्वा अस्मान् प्रेरितवद्भ्यः आचार्येभ्यः रामचन्द्रभट्टेभ्यः अपि संस्थापकतः धन्यवादान् समर्पयामि। एवम् अस्य कार्यक्रमस्य अस्याः कार्यशालायाः आयोजने साहाय्यम् आयोजनं च कृतवद्भ्यः वेदविज्ञानशोधसंस्थानम् एवं कर्नाटकसंस्कृत यूनिवर्सिटी उभयोः कृतेपि धन्यवादान् समर्पयामि। विशेषेण आचार्यान् पुष्करदेवपूजारी वर्यानपि धन्यवादान् समर्पयितुमिच्छामि। एवमेव एतत् गूगल मीट आयोजनार्थं साहाय्यं कृतवद्भ्यः आनन्ददेसाई तेभ्यः अपि धन्यवादान् समर्पयामि। इतोपि विशेषेण अस्यां कार्यशालायाम् आरम्भतः आन्तं भागं ये गृहीतवन्तः याश्च गृहीतवन्तः छात्राः सर्वाभ्यः अपि धन्यवादान् समर्पयामि। एका सूचना वर्तते, यद्यपि भामती कार्यशाला सुसम्पन्ना तथापि कश्चन भागः अवशिष्टः आसीत्। तस्यापि व्याख्यानम् इतोपि वेदविज्ञानशोधसंस्थानं यूट्यूब चैनल मध्ये लभ्यते। एवं ग्रन्थः कश्चन चिकीर्षितः आसीत्, तस्यापि प्राकाश्यम् अग्रे भवति। कार्यक्रममिमं शान्तिमन्त्रपुरस्सरं समापयामः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। सर्वेभ्यः धन्यवादाः।